नमस्सर्वेभ्यः सुसायञ्च। अद्य वेदान्ते परिणामविवर्तवादयोः तुलना इति विषयं पठामः। आदौ परिणामवादः साङ्ख्यस्य कार्यकारणविषयकः सिद्धान्तः अस्ति। सिद्धान्तद्वयं सत्कार्यवादस्य द्वौ भेदौ स्तः। परिणामवादः विवर्तवादः च। साङ्ख्यं वदति उत्पत्तेः प्रागपि कार्यं कारणे अव्यक्ततत्त्वेन निषेधति। वस्तुतस्तु कार्यकारणयोः मध्ये न भिन्नता। कार्यस्य अव्यक्तावस्था एव कारणम् इत्युच्यते, किञ्च कारणस्य व्यक्तावस्था एव कार्यम् इत्येतां संज्ञामश्नुते। न तत्र तात्विकः भेदः व्यवहारवशादेव इदं कार्यम् इदं कारणम् इत्यनेन प्रकारेण अभिधीयते। साङ्ख्यस्य एषः सिद्धान्तः सत्कार्यवादः वा परिणामवादः इति कथ्यते। यथा साङ्ख्यकारिकायाम् असदकरणादुपादानग्रहणात् सर्वसम्भवाभावात् शक्तस्य शक्यकरणात् कारणभावाच्च सत्कार्यम्। साङ्ख्यवृद्धाश्च सत्कार्यवादपक्षे प्राहुः सदैव कार्यमुत्पद्येत् उत्पत्तेः पूर्वं कारकरूपकम् आविर्भावतिरोभावौ जन्मनाशावुदीरितौ इति। ते हि दुग्धं सदैव दधिरूपेण परिणमते। तद्दधिकार्यान्तरं दुग्धात् भिन्नं च न भवतीत्यादि दृष्टान्तोपस्थापनपुरस्सरं नैजं मतमिदं सुदृढतया परिपुष्णन्तः। स्वोत्पत्तेः पूर्वं कार्यं नासीदेव, पश्चात् कारणसामग्रीवशात् उत्पद्यत इति। कार्यकारणयोः अन्यत्वं परमार्थतः सत्यम् इत्येतम् असत्कार्यवादं नैयायिकानाम्। असतः कार्यस्य कारणव्यापारसहस्रैरपि कर्तुमशक्यत्वात्। न हि नीलं शिल्पिसहस्रेणापि पीतं कर्तुं पार्यते। कारणे असतः कार्यस्य कार्यसत्तया सह सम्बन्ध असम्भवाच्च। कापिलसूत्रं वर्तते नासादुत्पादो न शृङ्गवत्, अर्थात् न हि अविद्यमानं शशशृङ्गं कदापि शशे शृङ्गरूपकार्यसत्तां भजते। कार्यं सदा कारणे व्यक्तरूपेण, कार्ये कारणम् अव्यक्तरूपेण वा विद्यमानोऽस्ति। विवर्तवादः कारणस्य एव एकमात्रसत्ता स्वीक्रियते। विवर्तवादः कारणमेव कार्यस्वरूपेण भासते इति। कारणस्यैव सत्यत्वं न तु कार्यस्य सत्यत्वम् इत्येतं वेदान्तीनां विवर्तवादः च। असति बाधे प्रत्यक्षसिद्धपदार्थस्य मिथ्यात्व असम्भवात् कार्यं न असत्यम् इत्युच्यते। अर्थात् कार्यः सत् असत् इत्यनेन विलक्षणम् एकम् अनिर्वचनीयव्यापारं मन्यते। एषा दृष्टिः शाङ्करादि अद्वैतवेदान्तीनां वर्तन्ते। यथा अतत्त्वतोऽन्यथा प्रथा विवर्तः इदं जगन्मायायाः परिणामः तु अस्ति।
परं ब्रह्मणः विवर्तः अस्ति। अद्वैतानुसारं ब्रह्मणा एव इदं नामरूपात्मकं जगत् उत्पन्नः भवति। परन्तु जगत् असत्यः कपोलकल्पना वर्तते। ब्रह्म एव एकमात्रसत्ता वर्तते। जगति केवलं प्रतीतिः भवति, सः असत्यः। इदं सिद्धान्तं विवर्तवादस्य विद्यते। यथा आकारस्य सत्ता द्रव्योपरि वर्तते। आकृतिः अनित्या, द्रव्यं नित्यम्। अतः कारणमेव एकमात्रसत्ता मन्यते। विवर्तवादः तु वेदान्तपक्षः। अद्वैतवेदान्तानुसारं विवर्तवादः स्वीक्रियते। अस्य वादस्य परिकल्पना परब्रह्मणः विकारमयः अनित्यदुःखरूपस्य जगतः कारणत्वसिद्ध्यर्थं कृता अस्ति। वस्तुनः स्वस्वरूप अपरित्यागेन अर्थात् तत्त्वराहित्येन वस्त्वन्तरमिथ्याप्रतीतिः विवर्तभावः। यथा शुक्तौ रजतस्य रज्जौ सर्पस्य प्रतीतिः विवर्तः। अत एव वेदान्तपरिभाषायाम् उक्तं स तत्त्वतो अन्यथा प्रथा विकार इत्युदीरितः अतत्त्वतोऽन्यथा प्रथा विवर्त इत्युदाहृतः इति। अर्थात् कस्यापि वस्तुनः तत्त्वसहितपरिवर्तनं विकारः इत्युच्यते। परन्तु तत्त्वराहित्येन मिथ्यारूपेण वा एकस्मिन् वस्तुनि अन्यस्य वस्तुनः आभासः विवर्तः इत्युच्यते। यथा रज्जौ सर्पस्य प्रतीतिः। अत्र रज्जु अधिष्ठानं, सर्पः च आरोपः। पुनः धर्मराजाध्वरीन्द्रेण वेदान्तपरिभाषायां कथितमस्ति यत् परिणामो नाम उपादानसमसत्तागकार्योत्पत्तिः, विवर्तो नाम उपादानविषमसत्ताकार्योत्पत्तिः इति वेदान्तपरिभाषायाम्। अतः कारणरूपरज्जोः कार्यरूपसर्पः विवर्तरूपमस्ति। एवं प्रकारेण कार्यरूपं जगत् कारणरूपस्य ब्रह्मणः विवर्तरूपमस्ति। एवं स्वीकृते ब्रह्मणः अविकारित्वं सिद्ध्यति। अत्र मृतः विवर्तरूपं खडः वर्तते। शङ्कराचार्यमतानुसारं केनापि मृद्भिन्नतया स्वरूपं खडस्य सन्दर्शयितुं न शक्यते। अतो खडः कल्पित एव मोहात् मृदेव सत्यं परमार्थभूतम्। वेदान्तसारस्य सुबोधिनी टीकायां विवर्तस्य लक्षणमुक्तमस्ति यत् विवर्तभावः तु वस्तुनः स्वस्वरूप अपरित्यागेन स्वरूपान्तरेण मिथ्याप्रतीतिः। यथा रज्जुः स्वस्वरूप अपरित्यागेन सर्पाकारेण मिथ्या प्रतिभासते इति। विद्यारण्यः पञ्चदशी नामकग्रन्थे प्रतिपादयति यत् सांख्यानां परिणामवादस्वीकारे ब्रह्मणि अनित्यत्वादिदोषः समुदेति। तद्वारणाय ब्रह्माद्वैतिनः ब्रह्मणः अविकारित्वं साधनार्थं कारणरूपनित्यब्रह्मणः कार्यरूपम् अनित्यं जगदिदं विवर्तरूपं न तु परमार्थतः इति आमनन्ति। अत एव वेदान्तपरिभाषायामपि प्रोक्तं परिणामो नाम उपादानसमसत्तागकार्योत्पत्तिः,
विवर्तो नाम उपादान विषमसत्तागकार्योत्पत्तिः इति। इत्थं च शुक्त्यवच्छिन्नचैतन्यनिष्ठा विद्या रजताकारेण रजतरूप अर्थाकारेण च परिणमते इति धर्मराजाध्वरीन्द्रवचसा शुक्तिरूप्यस्य विवर्तत्वं सिद्ध्यति। यथा मृद्विवर्तरूपः खडः मृद्येव विलीयते तथैव अन्ते सर्वं जगत् चैतन्यरूपे ब्रह्मणि विलीयते। परमार्थतः ब्रह्म एव सत्यम् इति विवर्तमूलम्। तदुक्तं विवर्तवादस्य हि पर्वभूमिः वेदान्तवादे परिणामवादः व्यवस्थितेऽस्मिन् परिणामवादः स्वयं समायाति विवर्तवादः इति। एवं परिणामवाद विवर्तवादयोः तुलना समाप्ता। धन्यवादः।